പ്രിയ പ്രേക്ഷകः अत्र मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् हिरण्याक्षवदं भूदेव्याः मोचनं च इति 13 दशकात् समुद्धृतः 7मः श्लोकः अहमत्र पठामि। भवच्चक्रज्योतिष्खणलवनिपातेन विधुते तदो मायाचक्रे विदधघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रभृतिभिः अभिष्ठन्दमसुरं कराग्रेण स्वेन श्रवणपदमूले निरवधीः। अथ श्लोकस्य पदच्छेदः भवच्चक्रज्योतिष्खणलवनिपातेन विधुते ततः मायाचक्रे विदधघनरोषान्धमनसं गरिष्ठाभिः मुष्टिप्रहृतिभिः अभिघ्नन्दम् असुरं कराग्रेण स्वेन श्रवणपदमूले निरवधीः। अनन्तरं श्लोकस्य अन्वयः ततः भवश्चक्रज्योतिष्खणलवनिपातेन मायाचक्रे विधुते सति विदधघनरोषान्धमनसं गरिष्ठाभिः मुष्टिप्रहृतिभिः अभिघ्नन्दम् असुरं कराग्रेण स्वेन श्रवणपदमूले निरवधीः। अन्ते श्लोकस्य अस्य सारांशश्च भवतः सुदर्शनचक्रस्य स्फुलिङ्गपादेन असुरस्य सर्वे मायाप्रयोगाः निष्प्रभावाः एव अभवन्। तत्समये क्रोधाधिक्यात् विवेकरहितः सन् भवन्तं मुष्टिभिः ताड्यमानस्य तस्य असुरस्य श्रोत्रमूले भवान् स्वकराग्रेण संस्पृश्य तम् अवधीः। धन्यवादः।